Now we'll try to understand how is the essence of everything. Starting from shloka number 8. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya prabhasmi shashisurayaho pranavah sarva vedesho shabdah khe paurusham nrisho. Rasoham apsu kaunteya
प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु
रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु
शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः।
प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय
प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु
रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयः प्रणवः सर्ववेदेषु
शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः
प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय
प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु
रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु
शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु प्रभास्मि शशिसूरयोः
प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूरयोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु।